देखने जा रहे हैं वाजीकरण अध्याय तत्पूर्व आतुर रक्षा सूत्र। कृत्यानां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तदनुमन्यताम्। नागा पिशाच गन्धर्वाः पितरो यक्ष राक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तु निवासाश्च पान्तु त्वान्ते नमस्कृतः। पान्तु त्वान् मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः। अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन्ते पर्जन्या अभिरक्षतु। प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्य दिशश्रोत्रे चन्द्रमा पाति ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वाप्याययन्त्यापो रोमाणि ओषधयस्तथा। आकाशं खानि ते पान्तु देहं तव वसुन्धरा वैश्वानरशिरः विष्णुस्तव पराक्रमं। पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवौ एता देहे विशेषेण तव नित्या हि देवताः। एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि। स्वस्ति ते भगवान् ब्रह्मा स्वस्ति देवाश्च कुर्वतां स्वस्ति अग्निश्चैव वायुश्च स्वस्ति देवास इन्द्रकाः। पितामह कृता रक्षा स्वस्ति आयुर्वर्धतां तव इत्यस्ते प्रशाम्यन्तु सदा भव गतव्यथा इति स्वाहा। एतैः वेदात्मकैर्मन्त्रैः कृत्या व्याधिविनाशनैः मयैव कृतरक्षस्त्वं दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। द्वितीय अध्याय वाजीकरण अध्याय प्रथमः पादः अथातः संयोगशरमूल्यं वाजीकरणपादं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। वाजीकरणम् अन्वीक्षेत् पुरुषो नित्यमात्मवान् तदायात्तौ हि धर्मार्थौ प्रीतिश्च यश एव च पुत्रस्य आयतनं हि एतद्गुणाश्च एते सुताश्रयाः। वाजीकरणम् अग्र्यञ्च क्षेत्रं स्त्रिया प्रहर्षिणी इष्टा हि एकैकशो अप्यार्था परं प्रीतिकरा स्मृतः। किं पुनः स्त्री शरीरे ये संघातेन प्रतिष्ठितः संघातो हि इन्द्रियार्थानां स्त्रीषु न अन्यत्र विद्यते। स्त्रियाश्रयो हि इन्द्रियार्थो यः स प्रीतिजननोऽधिकं। स्त्रीषु प्रीतिर्विशेषेण स्त्रीषु अपत्यं प्रतिष्ठितं। धर्मार्थौ स्त्रीषु लक्ष्मीश्च स्त्रीषु लोका प्रतिष्ठितः। सुरूपा यौवनस्तथा सुरूपा यौवनस्था या लक्षणैर्या विभूषिता या वश्या शिक्षिता या च सा स्त्री वृष्यतमा मता। नानाभक्त्या तु लोकस्य दैवयोगाच्च योषितां तन्तन् प्राप्य विवर्धन्ते नरं रूपादयो गुणाः। वयोरूपवचो हावैर्या यस्य परमाङ्गना प्रविशत्याशु हृदयं दैवाद्वा कर्मणोऽपि वा। हृदयस्योत्स्वरूपा या समानं मनश्शया समानसत्वा यावश्या या यस्य प्रियते प्रियैः। या पाशभूता सर्वेषाम् इन्द्रियाणां परैर्गुणैः। यया वियुक्तो निस्त्रीकमरतिर्मन्यते जगत्। यस्या ऋते शरीराणां धत्ते शून्यमिव इन्द्रियैः। शोक उद्वेग आरतिर्भैर्यां दृष्ट्वा न अभिभूयते याति यां प्राप्य विस्रम्भं दृष्ट्वा रुष्यत्यतिव्याम्। अपूर्वामिव यां याति नित्यं हर्षाति वेगताः गत्वा गत्वापि बहुशो यां तृप्तिं नैव गच्छति। सा स्त्री वृष्यतमा तस्य नानाभावा हि मानवाः। अतुल्यगोत्रां वृष्याञ्च प्रहृष्टां निरुपद्रवां शुद्धस्नातां वज्रनारीम् अपत्यार्थिं निरामयाः। अच्छायश्च ऐक्यशाखश्च निष्फलश्च यथा द्रुमः अनिष्टगन्धश्च एकश्च निरपत्यस्तथा नरः। चित्रदीपा सरशुष्कम धातुर्धातु सन्निभाः निष्प्रजस्तृण पुलीति मंतव्या पुरुषाकृतिः। अप्रतिष्ठश्च नग्नश्च शून्यश्च एकेन्द्रियश्च न मंतव्यो निष्क्रियश्चैव यस्यापत्यं न विद्यते। बहुमूर्तिर्बहुमुखो बहुव्यूहो बहुक्रियः बहुचक्षुर्बहुज्ञानो बहुवात्मा च बहुप्रजाः। मङ्गल्योऽयं प्रशस्योऽयं धन्योऽयं वीर्यवाणयं बहुशाखोऽयमिति च स्तूयते न बहुप्रजाः। प्रीतिर्बलं सुखं वृत्तिर्विस्तारो विपुलं कुलं यशोलोका सुखोदरकास्तुष्टिश्च आपत्यसंश्रिताः। तस्मादापत्यम् अन्विच्छन् गुणांश अपत्यसंश्रितान् वाजीकरणनित्या स्यादिच्छन् कामसुखानि च उपभोगसुखान् सिद्धान् वीर्यापत्यविवर्धनान्। वाजीकरणसंयोगान् प्रवक्ष्याम्यात उत्तरम्।
शरमूलेक्षु मूलानि काण्डेक्षु सैक्षुवालिका शतावरी पयस्या च विदारी कण्टकारिका जीवन्ती जीवको मेधा वीरा चर्षभकौ बला रुद्धिर्गोक्षुरुकमरास्नासात्मगुप्ता पुनर्नवा येषां त्रिपलिकान् भागान् माषाणाम् अडकं नवं विपाचे जलद्रोणे चतुर्भागं च शेषयेत् तत्र पेष्यानि मधुकं द्राक्षा फल्गूनि पिप्पली आत्मगुप्ता मधुकानि खर्जुराणि शतावरी विदार्यामलक्क इक्षूणां रसस्य च पृथक् पृथक् सर्पिषश्च अणकं दद्यात् क्षीरद्रोणं च तद्भिषक् साधयेत् घृतशेषं च सुपूतं योजयेत् पुनः शर्करायास्तु गाक्षीर्यश्चूर्णैः प्रस्तोन्मितैः पृथक् फले चतुर्भिर्भागाद्या फलेन मरीचस्य च त्वगेला केशराणां च चूर्णे अर्धफलोन्मितैः मधुनः कुळवाभ्यां च द्वाभ्यां तत्कारयेद्भिषक् पलिका गुलिकास्त्यानास्ता यथाग्निं प्रयोजयेत् एष वृष्या परं योगो बृहणो बलवर्धनाः अनेन अश्व इव उदीर्णो बलिलिंगं समर्पयेत् माषाणाम् आत्मगुप्ताया बीजानाम् अडकं नवं जीवकर्षभकौ वीरां मेधां वृद्धिं शतावरीं मधुकं च अश्वगन्धां च साधयेत् कुरवोन्मितां तसे तस्मिन् घृतप्रस्थं गव्यं दशगुणाः पयाः विदारीणां रसप्रस्थं प्रस्थम् इक्षुरसस्य च दत्त्वा मृद्वग्नीनां साध्यं सिद्धं सर्पिर्निधापयेत् शर्करा आयासतु गाक्षीर्याः क्षोद्रस्य च पृथक् पृथक् भागांशतुष्फलांस्तत्र पिप्पल्याश्चावपेत्फलम् फलं पूर्वमतो लिढ्वा ततो अन्नम् उपयोजयेत् य इच्छेदक्षयं शुक्रं शेफश्च उत्तमं बलम् इति वाजीकरणं घृतं शर्करामाश विदलास्तुघा क्षिरीपयो घृतं गोधूमचूर्णषष्ठानि सर्पिष्युत्कारिकां पचेत् तां नातिपक्वां मृद्वितां कोक्कुटे मधुरे रसे सुगंधे प्रक्षिपे दुष्णे यथा सांद्री भवेद्रसाः एष पिण्डरसो वृष्याः पौष्टिको बलवर्धनाः अनेन अश्व इवोदीर्णो बलिलिङ्गं समर्पयेत् शिखितिर्हंसानाम् एवं पिण्डरसो मतः बलवर्णस्वरकरः पुमांस्तेन वृषायते इति वाजीकरणपिण्डरसः घृतं माषान् सबस्ताण्डान् साधयेत् माहिषे रसे भर्जयेत् तं रसं पूतं फल आम्लं नवसर्पिषि ईषत्सलवनं युक्तं धान्यजीरकनागरैः एष वृष्यश्च बल्यश्च बुहणश्च रसोत्तमः इति वृष्यमाहिषरसः चटकास्तित्तिरिरसे तित्तिरिन् कोक्कुटीरसे कुक्कुटान् बार्हिणरसे हंसे बार्हिणमेव च नवसर्पिषि सन्तप्तान् फलाम् आम्लान् कारयेद्रसान् मधुरान् वा यथा सात्म्यं गन्धाढ्यान् बलवर्धनान् इत्यन्ये वृष्यरसः तृप्तिं चटकमांसानां गत्वा यो अनुपिबेत् पयः न तस्य लिङ्गशैथिल्यं सात्म्य शुक्रक्षयो निशि इति वृष्यमांसं माशयूषेण यो भुक्त्वा घृताढ्यं पष्टिकोदनं पयः पिबति रात्रिं स कृत्वा जागरति वेगवान् इति वृष्यमाशयोगः मनास्वपिति रात्रिषु नित्यस्तब्धेन शेफसा तृप्तः कुक्कुटमांसानां भृष्टानां नक्ररेतसि इति वृष्यः कुक्कुटमांसप्रयोगः निस्त्राव्यमत्स्याण्डरसं भृष्टं सर्पिषि भक्षयेत् हंसबर्हीन् दक्षाणाम् एवं अंडानि भक्षयेत् इति वृष्ण्डरसः भवतश्चात्र स्रोतसु शुद्धेषु अमले शरीरे वृष्यं यदानामितमत्तिकाले वृषायते तेन परं मनुष्यस्तद्ब्रूहणं चैव बलप्रदं च तस्मात् पुराशोधनमेव कार्यं बलानुरूपं न हि वृष्ययोगाः सिद्ध्यन्ति देहे मलिने प्रयुक्ता क्लिष्टे यथा वाससी रागयोगाः तत्र श्लोको वाजीकरण सामर्थ्यं क्षेत्रं स्त्रियस्य चैव च ये दोषा निरपत्यानां गुणापुत्रवताञ्च ये दशपञ्च च संयोगा वीर्यापत्य विवर्धनाः उक्तास्ते शरमूलीये पादे पुष्टि बलप्रदः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सास्थाने वाजीकरण अध्याये संयोग शरमूलियो नाम वाजीकरणपादः प्रथमः वाजीकरण अध्याये द्वितीयः पादः अर्थात आसिक्त शिरिकं वाजीकरणपादं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः आसिक्ति शिरम आपूर्णम अशुष्कं शुद्धषष्टिकम् उदूखले समापोत्य पीडयेत् शिरमर्दितं गृहीत्वा तं रसम्पूतं गव्येन पयसा सह बीजानाम् आत्मगुप्ताया धान्यमाशरसेन च बलाया शूर्पपर्ण्याश्च जीवन्त्या जीवकस्य च रुद्रर्षभकाकोली श्वदंष्ट्रा मधुकस्य च शतावर्या विदार्याश्च द्राक्षा खर्जुरयोरपि संयुक्तं मात्रया वैद्याः साधयेत् तत्र चावपेत् तुगाक्षिर्याः समाशानां शालीनां षष्टिकस्य च गोधूमानां च चूर्णानि यैः स सान्द्री भवेद्रसः सान्द्रीभूतं च कुर्यात् प्रभूतं मधुशर्करं गोटिका बदरे स्तुल्यास्ताश्च सर्पिषि भर्जयेत् या तथा अग्निप्रयुञ्जान क्षीरमांसरशासनः पश्यत्यापत्यं विपुलं वृद्धोऽप्यात्मजं क्षयम्
इति अपत्यकारी षष्टिकादिगुटिका। चटकानां सहंसानां दक्षाणां शिखिनां तथा शिशुमारस्य नक्रस्य भिषक् शुक्राणि संहरेत्। गव्यं सर्पिर्वराहस्य कुलिङ्गस्य वसाम् अपि षष्टिकानां च चूर्णानि चूर्णं गोधूमकस्य च। एभिः पुपलिकाः कार्या शष्कुल्या वर्तिकास्तथा पूपाधानाश्च विविधा भक्ष्या च अन्ये पृथक्विधाः। येषां प्रयोगात् भक्ष्याणां स्तब्धेन अपूर्णरेतसा श्वेपसा वाजिवद्याति यावत् शीघ्रं स्त्रियो नरः इति वृष्य पूपलिकादियोगः। आत्मगुप्ता फलं माशान् खर्जुराणि शतावरीं शृङ्गाटकानि मृद्विकां साधयेत्। प्रसृतोन्मिता क्षीरप्रस्थं जलप्रस्थम् एतत् प्रस्तावशेषितं शुद्धेन वाससा पूतं योजयेत्। प्रसृतैस्त्रिभिः शर्करा यास्तुगाक्षुर्याः सर्पिषो अभिनवस्य च तत्पायेत् सक्षोद्रं षष्टिकान्नं च भोजयेत्। जरापरितोऽप्यबलो योगेन आनेन विन्दति नरोपत्यं सुविपुलं युवेव च स ऋष्यति इति अपत्यकरः स्वरसः। खर्जुरीमस्तकं माशान् पयस्यां च शतावरीं खर्जुराणि मधुकानि मृद्विकामजडाफलम् फलोन्मितानि मतिमानः साधयेत् सलिलाढके। तेन पादावशेषेण क्षीरप्रस्थं विपाचयेत्। क्षीरशेषेण तेन दद्यात् घृताढ्यं पौष्टिकौदनं स शर्करेण संयोग एष वृष्या परं स्मृतः इति वृष्यक्षीरम्। जीवकर्षभकौ मेदां जीवन्तीं श्रावणीद्वयं खर्जूरं मधुकं द्राक्षां पिप्पलिं विश्वभेषजं शृङ्गाटकं बिदारीं च नवं सर्पीपयोजनं सिद्धं घृतावशेषं तच्छर्करा क्षोद्रषष्टिकं शोद्रपादिकं षष्टिकान्नेन संयुक्तम् उपयोज्यं यथाबलं वृष्यं बल्यं च वर्ण्यं च कण्ठ्यं बृहणमुत्तमम् इति वृष्यघृतं। दध्नासरा शरच्चन्द्रसन्निभं दोषवर्जितं शर्करा क्षोद्रमरीचैस्तुगाक्षीर्या च बुद्धिमान् युक्त्या युक्तं ससूक्ष्म एलं नवे कुम्भे शुचौपटे मार्जितं प्रक्षिपेक्षिते घृताढ्ये षष्टिकौदने पिबेत् मात्रां रसालायास्तं भुक्त्वा षष्टिकौदनं वर्णस्वरबलोपेताः पुमांस्तेन वृषायते। वृष्योदधिसरप्रयोगः। चन्द्रांशुकल्पं पयसा घृताद्यं षष्टिकोदनं शर्करा मधुसंयुक्तं प्रयुञ्जानो वृषायते इति वृष्यः षष्टिकोदन प्रयोगः। तप्ते सर्पिषि नक्राण्डं ताम्रचूडाण्डमिश्रितं युक्तं षष्टिकचूर्णेन सर्पिषाभिनवेन च पक्त्वा पूपलिकाः खादेद्वारुणि मण्डपो नरः य इच्छेद श्ववदन्तुं प्रसेक्तुं गजवच्चयाः इति वृष्य पूपलिकाः। भवतश्चात्र एतैः प्रयोगैर्विधिवद्वपुष्मान् वीर्योपपन्ना बलवर्णयुक्ताः हर्षान्वितो वाजिवद् अष्टवर्षो भवेत् समर्थश्रवराङ्गनासु यद्यच्च किञ्चित् मनसा प्रियं स्याद् रम्या वनान्ता पुलिनानि शैलाः इष्टा स्त्रियो भूषणगन्धमाल्यं प्रिया वयस्याच्च तदत्र योग्यं। तत्र श्लोकः। आसक्ति शिरिके पादे ये योगा परिकीर्तिताः अष्टावापत्यकामैस्ते प्रयोज्या पौरुषार्थिभिः इति अग्निवेशकृते तन्त्रे चरकप्रति संस्कृते चिकित्सास्थाने वाजीकरणाध्याये आसक्तिशिरिकं नाम वाजीकरणपादो द्वितीयः। वाजीकरणाध्याये तृतीयः पादः अथातो माशपर्णभृतीयं वाजीकरणपादं व्याख्यास्यामः इति अस्माः भगवानात्रेयः। माशपर्णभृतं धेनुं गृष्टिं पुष्टां चतुस्तनीं समानवर्णवत्सां च जीवत्वत्सां च बुद्धिमान् रोहिणीम् अथवा कृष्णामूर्ध्वशृङ्गीम् अदारुणाम् इक्ष्वादामर्जुनादां वा सान्द्रक्षीरां च धारयेत्। केवलं तु पयस्तस्याः श्रुतं वा श्रुतमेव वा शर्कराक्षोद्रसर्पिभिर्युक्तं तद्गृह्यमुत्तमम्। शुक्रलैर्जीवनीयैश्च बृहणैर्बलवर्धनैः क्षीरसञ्जननश्चैव पया सिद्धं पृथक् पृथक् युक्तं गोधूमचूर्णेन स घृतक्षोदरशर्करं पर्यायेन प्रयोक्तव्यम् इच्छिता शुक्रमक्षयं मेदां पयस्यां जीवन्तीं विदारीं कण्टकारिकां स्वदंष्ट्राक्षरिकां माशान् गोधूमाक्षालिषष्टिकान् पयस्यार्धोदके पक्त्वा कार्षिकान् अडकोन्मिते विवर्जयेत् पयशेषं तत्पूतं क्षोद्रसर्पिषा युक्तं स शर्करं पीत्वा वृद्धा सप्तितोऽपि वा विपुलं लभते अपत्यं युवे च स रुष्यति। मण्डलीर्जातरूपस्य तस्या एव पया श्रुतम् अपत्यजननं सिद्धं सघृत क्षोद्रशर्करं त्रिंशत्सुपिष्टा पिप्पल्याः प्रकुञ्चे तैलसर्पिषोः भृष्ट्वा सशर्करा क्षुद्राः क्षीरधार अवदोहिताः पीत्वा यथाबलं चोर्ध्वं षष्टिकं क्षीरसर्पिषा भुक्त्वा न रात्रिं स्तब्धं लिङ्गं पश्यति नाक्षरन् इति वृष्यः पिप्पलयोगः। स्वदंष्टाया विदार्याश्च रसे क्षीरचतुर्गुणे घृताढ्यः साधितो वृष्या माशषष्टिकपायसाः इति वृष्यपायस्य योगः। फलानां जीवनीयानां स्निग्धानां रुचिकारिणां कुडवश्चूर्णितानां स्यात् स्वयं
गुप्ताफलस्य च कुडवश्चैव माषाणां द्वौ च तिलमुद्गयोः गोधूमशालिचूर्णानां कुडवा कुडवो भवेत् सर्पिषा कुडवश्च एकस्तत्सर्वं क्षीरमर्दितं पक्त्वा पूपलिकाः खादेत् हृदया सूर्यस्य योषिताः इति वृष्य पूपलिकाः घृतं शतावरीगर्भं क्षीरे दशगुणे पचेत् शर्करा पिप्पलिक्षोदरयुक्तं तद्वृष्यमुत्तमम् इति वृष्य शतावरीघृतम् कर्षं मधुकचूर्णस्य घृतक्षोदरसमांशिकं प्रयुक्तेय पयश्चानु नित्यवेगासना भवेत् इति वृष्यमधुकयोगः घृतक्षीराशनो निर्भिर्निर्व्याधिर्नित्यगो युवा संकल्पप्रवणो नित्यं नरः स्त्रीषु वृषायते कृतैककृत्या सिद्धार्था ये च अन्यान् अनुवर्तिनाः कलासु कुशलास्तुल्याः सत्त्वेन वयसा च ये कुलमाहात्म्या दाक्षिण्यशीलशौच समन्विताः ये कामनित्या ये दृष्ट्वा ये विशोकागतव्यथाः ये तुल्यशीला ये भक्ता ये प्रिया ये प्रियं वदाः तेर्नराः सविश्रब्धाः सुवयस्तेर्वृषायते अभ्यङ्ग उत्सादनस्नान गन्धमाल्य विभूषणैः गृहशय्या आसनसुखैः वासोभिहतैः प्रियैः विहङ्गानां ऋतैरिष्टैः स्त्रीणां च आभरणस्वनैः संवाहनेर्वरस्त्रीणाम् इष्टानां च वृषायते मत्तद्विरेफाचरिताः सपद्माः सलिलाशयाः जात्योत्पलसुगन्धीनि शीतगर्भगृहाणि च नद्यफेनोत्तरीयाश्र गिरयो नीलसानवाः उन्नतिर्नीलमेघानां रम्यचन्द्रोदया निशः वायवाः सुखसंस्पर्शाः कुमुदाकरगन्धिनाः रतिभोगक्षमा रात्र्याः सङ्कोचा गुरुवल्लभाः सुखासहा वा परपुष्टधृष्टाः फुल्लावनन्ता विशदान्नपानाः गान्धर्वशब्दाश सुगन्धयोगा सत्वं विशालं निरुपद्रवञ्च सिद्धार्थचाभिनवश्च कामा स्त्रीचायुधं सर्वमिहात्मजस्य वयो नवं जातमदष्ट्रकालो हर्षस्य योनि परमा नराणां तत्र श्लोकाः प्रहर्षयोनयो योगा व्याख्याता दशपञ्च च माशपर्णभृतयोऽस्मिन् पादे शुक्रबलप्रदाः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सास्थाने वाजीकरणाध्याये माशपर्णभृतयो नाम वाजीकरणपादस्तृतीयः वाजीकरणाध्याये चतुर्थः पादः अथातः पुमान् जातबलादिकं वाजीकरणपादं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः पुमान् यथा जातबलो यावदिच्छं स्त्रियो व्रजेत् यथा चापत्यवान् सद्यो भवेत् तद् उपेक्ष्यते न हि जातबलाः सर्वे नराश्च अपत्यभागिनाः बृहत्शरीरा बलिना सन्ति नारीषु दुर्बलाः सन्ति च अल्पाश्रया स्त्रीषु बलवन्तो बहुप्रजाः प्रकृत्या च बला सन्ति चामय दुर्बलाः नराश्च टक्वत् केचित् व्रजन्ति बहुशास्त्रीयं गजवच्च प्रसिञ्चन्ति केचित् बहुगामिनाः कालयोगबला केचित् अभ्यसनध्रुवाः केचित् प्रयत्नव्यर्ज्यन्ते वृषा केचित् स्वभावतः तस्मात् प्रयोगान् वक्ष्यामो दुर्बलानां बलप्रदान् सुखोपभोगान् बलिनां भूयश्च बलवर्धनान् पूर्वं शुद्धशरीराणां निरूहैः स अनुवासनैः बलापेक्षि प्रयुञ्जीत शुक्रापत्यविवर्धनान् घृततैलरसक्षीर शर्करा मधुसंयुताः वस्तया संविधातव्या क्षीरमांसरसाशिना पृष्ट्वा वराहमांसानि दत्त्वा मरीचसैन्धवे कोल्वद्गुलिका कृत्वा तप्ते सर्पिषि वर्तयेत् वर्तनस्तंभिस्तास्ताश्र प्रक्षेप्याकौ कुटे रसे घृताढ्ये गन्धपिशुने दधिताडीमरसारिके यथा न भिन्द्यात् गुटिकास्तथा तं साधयेद्रसं तं पिबन् भक्ष्यस्ताश्लभते शुक्रमक्षयं मांसानाम् एवम् अन्येषां मेद्यानां कारयेद्भिषक् गुटिका सरसास्तासां प्रयोगा शुक्रवर्धनाः इति वृष्या मांसगुटिकाः माशान् अंकुरिताः शुद्धान् वितूषान् साजडाफलान् घृताढ्ये माहिषरसे दधि दाडिमसारिके प्रक्षेपेत् मात्रया युक्तो धान्य जीरकनागरैः भुक्त्वा पीतश्च सरसः कुरुते शुक्रमक्षयम् इति वृष्यो माहिषरसः आर्द्राणि मत्स्यमांसानि शफुलिर्वा सुवर्जिताः तप्ते सर्पिषि यः खादेत् स गच्छेत् त्रिषु नक्षयं घृतभुष्टान् रसेच्छागे रोहितान् फलसारिके अणुपीतरसान् स्निग्धान् आपत्यार्थिं प्रयोजयेत् इति वृष्य घृतभृष्टमत्स्यमांसानि कुट्टुकं मत्स्यमांसानां हिङ्गुसैन्धवधान्यकैः युक्तं गोधूमचूर्णेन घृते पूपलिका पचेत् माहिषे च रसे मत्स्यान् स्निग्धाम्ललवणान् पचेत् रसे च अणुगते मांसं पोथयेत् तत्र चावपेत् मरीचं जीरकं धान्यम् अल्पं हिङ्गुनवं घृतं माशपुपलिकानां तद्
तम उपकल्पयेत एतौ पुपलिका योगो बृहणो बलवर्धनो हर्षसौभाग्यात् पुत्रो परम शुक्राभिवर्धनो इति वृक्षो पुपलिका योगो माशात्मगुप्ता गोधूमशाली षष्टिकपैष्टिकं शर्कराया विदार्याश्च चूर्णम् इक्षुरकस्य च संयोजमसृणे क्षीरे घृते पुपलिका पचेत् पयोऽनुपानास्ता शीघ्रं कुर्वन्ति वृषतां पराम् इति वृक्षा माशादिपुपलिकाः शर्करायास्तुलैका स्यादेका गव्यस्य सर्पिषाः प्रस्थो विदार्याश्चूर्णस्य पिप्पल्या प्रस्थ एव च अर्धाढकं तुगाक्षिर्याः क्षोद्रस्य अभिनवस्य च तत्सर्वं मूर्छितं तिष्ठेत् मार्तिके घृतभाजने मात्राम् अग्निसमां तस्य प्राता प्राता प्रयोजयेत् एष वृष्याः परं योगो बल्यो बृहणमेव च शतावर्या विदार्याश्च तथा माशात्मगुप्तयोः श्वदंष्ट्रायाश्च निष्क्वाथात् जलेषु च पृथक् पृथक् साधयित्वा घृतप्रस्थं पयस्य अष्टगुणे पुनः शर्करामधुयुक्तं तद् अपत्यार्थिं प्रयोजयेत् इति अपत्यकरं घृतम् घृतपात्रं शतगुणे विदारी स्वरसे पचेत् सिद्धं पुनः शतगुणे गव्ये पयसि साधयेत् शर्करायास्तुगाक्षिर्याः क्षोद्रस्य इक्षुरकस्य च पिप्पल्याः सा जडायाश्च भागैपादांशिकैर्युतम् गुटिका कार्येद्वैद्यो यथा स्थूलम् उदम्बरं तासां प्रयोगात् पुरुषा कुलिङ्गा इव हृष्यति इति वृष्यगुटिकाः शीतोपलापलशतं तदर्धं नवसर्पिषाः क्षोद्रपादेन संयुक्तं साधयेज्जलपादिकं सान्द्रं गोधूमचूर्णानां पादं स्तीर्णे शिलातले शुचौ श्लक्ष्णे समुत्कीर्य मर्दनेन उपपादयेत् शुद्धा उत्कारिका कार्यात् चन्द्रमण्डलसन्निभाः तासां प्रयोगात् नवान्नारी सन्तर्पयेत् नरः इति वृक्षोत्कारिका यत्किञ्चित् मधुरं स्निग्धं जीवनं ब्रूहणं गुरु हर्षणं मनसश्चैव सर्वं तद्वृक्षमुच्यते द्रव्ये एवं विधैस्तस्मात् भाविता प्रमदां व्रजेत् आत्मवेगेन च उदीर्णाः स्त्रीगुणैश्च प्रहर्षितः गत्वा स्नात्वा पया पीत्वा रसं वानुशयितना तथा स्यापयायते भूयाः शुक्रं च बलमेव च यथा मुकुलपुष्पस्य सुगन्धो नोपलभ्यते लभ्यते तद्विकाशात् तु यथा शुक्रं हि देहिना नर्ते वै षोडशाद्वर्षात् सप्तत्याः परतो न च आयुष्कामो नरास्त्रीभिः संयोगं कर्तुमर्हति अतिबालो हि असम्पूर्ण सर्वधातु स्त्रियं व्रजन् उपशुष्येत् सहसा तडागाम् इव काजलं शुष्कं वृक्षं यथा काष्ठं जन्तुदग्धं विजर्जरं स्पृष्टमाशु विशीर्येत् तथा वृद्धा स्त्रियो व्रजन् जरया चिन्तया शुक्रं व्याधिभिः कर्मकर्षणात् क्षयं गच्छन्त्यनशनात् स्त्रीणां च अतिनिषेवणात् क्षयात् भयात् विश्रम्भात् शोकात् स्त्रीदोषदर्शनात् नारीणाम् अरसज्ञत्वात् अविचारादसेवनात् तृप्तस्यपि स्त्रियोगान्तुं न शक्तिरुपजायते देहसत्त्वबलापेक्षी हर्षा शक्तिश्च हर्षजा रस इक्षो यथा दध्नि सर्पिस्तैलं तिले तथा सर्वत्रानुगतं देहे शुक्रं संस्पर्शनं तथा तत्स्त्रीपुरुषसंयोगे चेष्टा संकल्पपीडनात् शुक्रं प्रच्यवते स्थानात् जलम् आर्दात् पटादिव हर्षात् तर्षात् सरत्वाच्च पैच्छिल्यात् गौरवादपि अणुप्रवणभावाच्च द्रुतत्वात् मारुतस्य च अष्टाभ्य एभ्य हेतुभ्य शुक्रं देहात् प्रसिच्यते चरतो विश्वरूपस्य रूपद्रव्यं यदुच्यते बहलं मधुरं स्निग्धम् अविस्रं गुरुपिच्छिलम् शुक्लं बहु च यच्छुक्रं फलवत् तदसंशयं येन नारीषु सामर्थ्यं वाजीवत् लभते नरः व्रजेच्छाभ्यधिकं येन वाजीकरणमेव तत् तत्र श्लोको हेतुर्योगोपदेशस्य योगाद्वादश्च उत्तमाः यत्पूर्वं मैथुनात् सेव्यं यत् मैथुनादनु यदा न सेव्या प्रमदः कृत्स्ना शुक्रविनश्चयः निरुक्तं चैह निर्दिष्टं पुमान् जातबलादिके इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सास्थाने वाजीकरणाध्याये पुमाञ्जातबलादिको नाम वाजीकरणपादश्चतुर्थः समाप्तश्च अयं द्वितीयो वाजीकरणाध्यायः अथातो ज्वरचिकित्सितं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः विज्वरं ज्वरसन्देहं पर्यपुच्छत् पुनर्वसुं विविक्ते शान्तमासीनम् अग्निवेशाकृताञ्जलिः देहीन्द्रियमनस्तापि सर्वरोगाग्रजो बलि ज्वरप्रधानो रोगाणाम् उक्तो भगवता पुरा तस्य प्राणिसपन्नस्य ध्रुवस्य प्रलोदये प्रकृतिञ्च प्रवृत्तिञ्च प्रभावं कारणानि च पूर्वरूपम् अधिष्ठानं बलकालात्मलक्षणं व्यासतो विधिभेदाच्च पृथक् भिन्नस्य चाकृतिं लिङ्गमामस्य जीर्णस्य सौषधं च क्रियाक्रमम्
विमुञ्चतः प्रशान्तस्य चिह्नं यच्च पृथक् पृथक् ज्वरावसृष्टो रक्षश्च यावत् कालं यतो ततः प्रशान्तः कारणैर्यश्च पुनरावर्तते ज्वरः याश्चापि पुनरावृत्तं क्रिया प्रशमयन्ति तं जगद्हितार्थं तत्सर्वं भगवन् वक्तुमर्हसि तदग्निवेशस्य वचो निशम्य गुरुरब्रवीत् ज्वराधिकारे यद्वाच्यं तत्सौम्य निखिलं शृणु ज्वरो विकारो रोगश्च व्याधिरातङ्क एव च एकोऽर्थो नाम पर्यायैर्विविधैरभिधीयते तस्य प्रकृतिरुद्दिष्टा दोषा शारीरमानसाः देहिनं न हि निर्दोषं ज्वरसमुपसेवते क्षयस्तमो ज्वरपाप्मा मृत्युश्चोक्ता यमात्मकः पञ्चत्वप्रत्ययात् नॄणां क्लिश्यतां स्वेन कर्मणा इत्यस्य प्रकृतिः प्रोक्ता प्रवृत्तिस्तु परिग्रहात् निदाने पूर्वमुद्दिष्टा रुद्रकोपाच्च दारुणात् द्वितीये हि युगे शर्वम् अक्रोधव्रतमास्थितं दिव्यं सहस्रं वर्षाणाम् असुरा अभिदुद्रुवाः तपोविघ्नाशनाः कर्तुं तपोविघ्नं महात्मनः पश्यन् समर्थश्रुपेक्षाञ्चक्रे दक्षा प्रजापतिः पुनर्माहेश्वरं भागं ध्रुवं दक्ष प्रजापतिः यज्ञेन कल्पयामास प्रोच्यमानासुरैरपि रुचः पशुपेतर्याश्च शैव आहत्तयश्च याः यज्ञसिद्धिप्रदास्ताभिर्हीनं चैव स इष्टवान् अथोत्तीर्णव्रतो देवो बुद्ध्वा दक्ष व्यतिक्रमं रुद्रो रौद्रं पुरस्कृत्य भावम् आत्मविदात्मनः सृष्ट्वा ललाटे चक्षुर्वा दग्ध्वा तानासुरान् प्रभुः बालं क्रोधाग्निसन्तप्तम् असृजत् सन्ननाशनं ततो यज्ञासविध्वस्तो व्याधिताश्च दिवौकसाः दाहव्यथापरिताश्च भ्रान्ताभूतगणादिशः अथीश्वरं देवगणाः सप्तर्षिभिर्विभुं तमरुभिरस्तुवन् यावत् शैवे भावे शिवा स्थिताः शिवं शिवाय भूतानां स्थितं ज्ञात्वा कृताञ्जलिः भिया भस्मप्रहरणस्त्रीशिरा नवलोचनाः ज्वालामालाकुलो रौद्रो रस्वजङ्गोदराक्रमात् क्रोधाग्निरुक्तवान् देवम् अहं किं करवाणि ते तम उवाचेश्वर क्रोधं ज्वरो लोके भविष्यसि जन्मादौ निधने च त्वम् अपचारान्तरेषु च संतापासारुचिस्तृष्णा संगमर्दोरुदिव्यथा ज्वरप्रभावो जन्मादौ निधने च महत्तमः प्रकृतिश्च प्रवृत्तिश्च प्रभावश्च प्रदर्शितः निदाने कारणान्यष्टौ पूर्वोक्तानि विभागशाः आलस्यं नयने सासरे जृम्भणं गौरवं क्लमः ज्वलनातप वायवम्बुभक्तिद्वेषावनिश्चतौ अविपाकस्य वैरस्य हानिश्च बलवर्णयोः शीलवैकृतम् अल्पञ्च ज्वरलक्षणमग्रजं केवलं समनस्कञ्च ज्वर अधिष्ठानमुच्यते शरीरं बलकालस्तु निदाने सम्प्रदर्शितः ज्वरप्रत्यात्मिकं लिङ्गं सन्तापो देहमानसः ज्वरेणाभिशताभूतं न हि किञ्चित् तप्यते द्विविधो विधिभेदेन ज्वरशारीरमानसाः पुनश्च द्विविधो दृष्टाः सौम्यश्च अग्नेय एव वा अन्तर्वेगो बहिर्वेगो द्विविधा पुनरुच्यते प्राकृतो वैकृतश्चैव साध्यश्च साध्य एव च पुनः पञ्चविधो दृष्टा दोषकालबलाबलात् सन्ततः सततोऽन्यद्युस्तृतीयश्चतुर्थको पुनराश्रयभेदेन धातूनां सप्तधा मतः भिन्नकारणभेदेन पुनरष्टविधो ज्वरः शारीरो जायते पूर्वं देहे मनसि मानसाः वैचित्यम् अरतिर्ग्लानिर्मनस्सस्तापलक्षणम् इन्द्रियाणां च वैकृत्यं नेयं सन्तापलक्षणं वातपित्तात्मका शीतम् उष्णं वातकफात्मकः इच्छेत्तु भयम् एतु ज्वरो व्यमिश्रलक्षणाः योगवाः परं वायु संयोगादुभयार्थकृताः कृत्तेजसा युक्ता शीतकृत् सोमसंश्रयात् अंतर्दाहो अधिकस्तृष्णा प्रलाप श्वसनं भ्रमः सन्ध्यस्ति शूलमस्वेदो दोषवर्चो विनिग्रहः अन्तर्वेगस्य लिङ्गानि ज्वरस्येतानि लक्षयेत् संतापोऽभ्यधिको बाह्यस्तृष्णादीनाञ्च मार्दवं बहिर्वेगस्य लिङ्गानि सुखसाध्यत्वमेव च प्राकृतः सुखसाध्यस्तु वसन्त शरदुद्भवाः उष्णम् उष्णेन संवृद्धः पित्तं शरदि कुप्यति चितः शीते कफश्चैवं वसन्ते समुदीर्यते वर्षासु अम्लविपाकाभिरोद्भिद औषधिभिस्तथा संचितं पित्तम् उद्रिक्तं शरदात्ति तेजसा ज्वरं सञ्जनयत्याशु तस्य चानुबला कफः प्रकृतेव विसर्गस्य तत्र नानशनाद्भयम् अद्भिरौषधिभिश्च एव मधुराभिश्चितकफाः हेमन्ते सूर्यसन्तप्ताः स वसन्ते प्रकुप्यति वसन्ते श्लेष्मणा तस्मात् ज्वरः समुपजायते आदानमध्ये तस्यापि वातपित्तं भवेदनु आदावन्ते च मध्ये च बुद्ध्वा दोषबलाबलं शरदवसन्तयोर्विद्धान् ज्वरस्य प्रतिकारयेत् कालप्रकृतिमुद्दिश्य निर्दिष्टा प्राकृतो ज्वरः प्रायेण अनिलजो दुःखं कालेषु अन्येषु वैकृताः
हेतवो विविधास्तस्य निदाने सम्प्रदर्शिताः बलवत्सु अल्पदोषेषु ज्वरासाध्योऽनुपद्रवाः हेतुभिर्बहुभिर्जातो बलभिर्बहुलक्षणाः ज्वरप्राणान्तकृद्यश्च शीघ्रम् इन्द्रियनाशनाः सप्ताहद्वादशाः द्वादशाः तथैव च स प्रलापभ्रमश्वासस्तीक्ष्णो हन्याज्वरो नरं ज्वरक्षीणस्य शूनस्य गम्भीरो दीर्घरात्रिकाः असाध्यो बलवान् यश्च केशसीमन्तकृज्ज्वरः श्रोतभिर्विश्रुता दोषा गुरवो रसवाहिभिः सर्वदेहानुगास्तब्धा ज्वरं कुर्वन्ति सन्ततं दशाहं द्वादशाहं वा सप्ताहं वा सुदुस्सहाः स शीघ्रं शीघ्रकारित्वात् प्रशमं याति हन्ति वा कालदुष्य प्रकृतिर्भिर्दोषस्तुल्यो हि सन्ततं निष्प्रत्यनिका कुरुते तस्माद् सुदुस्सहाः यथा धातुंस्तथा मूत्रिन् पुरुषञ्चानिलादयाः युगपच्चानुपद्यन्ते नियमात् सन्तते ज्वरे स शुद्ध्या वापि शुद्ध्या वा रसादीनामशेषताः सप्ताहादिषु कालेषु प्रशमं याति हन्ति वा यदा तु नतिशुद्ध्यन्ति न वा शुद्ध्यन्ति सर्वशाः द्वादशे ते समुद्दिष्टाः सन्ततस्याश्रयास्तदा विसर्गं द्वादशे कृत्वा दिवसे अव्यक्तलक्षणं दुर्लभोपशमः कालं दीर्घमपि अनुवर्तते इति बुद्ध्वा ज्वरं वैद्य उपक्राम्येत्तु सन्ततं क्रियाक्रमं विधौ युक्ताः प्रागपतर्पणैः रक्तधात्वाश्रया प्रायो दोषा सततकं ज्वरं सप्रत्यनिका कुरुते कालवृद्धिक्षयात्मकम् अहोरात्रे सततकौ द्वौ कालावनुवर्तते कालप्रकृतिदुष्याणां प्राप्यैव अन्यतमाद्बलम् अन्ये दुष्कं ज्वरं दोषो रुद्ध्वा मेदो वहासिरः सप्रत्यनिको जनेत्ते कालमहर्निशि दोषोऽस्ति मज्जगः कुर्यात् तृतीयक चतुर्थकौ गतिर्द्वैक अन्तराय अन्येदुष्ट्यो यक्ता अन्यथा परैः अन्येदुष्कं ज्वरं कुर्यात् अपि संश्रित्य शोणितं मांसस्रोतस्यानुगतो जनयेत्तु तृतीयकं संश्रितो मेधसो मार्गं दोषश्च अपि चतुर्थकम् अन्येदुष्का प्रतिदिनं दिनं हित्वा तृतीयकः दिनद्वयं यो विश्रम्य प्रत्येति स चतुर्थकः अधिशेते यथा भूमिं बीजं काले च रोहति अधिशेते तथा धातुं दोषा काले च कुप्यति स वृद्धिं बलकालं च प्राप्य दोषस्तृतीयकम् चतुर्थकं च कुरुते प्रत्यनीकबलक्षयात् कृत्वा वेगं गतबलाः स्वे स्वे स्थाने व्यवस्थिताः पुनर्विवृद्धा स्वे काले ज्वरयन्ति नरमलः कफपित्तात् त्रिग्राही पृष्ठात् वातकफात्मकः वातपित्तात् शिरोग्राही त्रिविधा स्यात् तृतीयकः चतुर्थको दर्शयति प्रभावं द्विविधं ज्वरः जङ्घाभ्यां श्लेष्मिका पूर्वं शिरस्ततो अनिलसम्भवाः विषमज्वर एवान्यश्चतुर्थक विपर्ययः त्रिविधो धातुरेकेको द्विधातुस्था करोति इयं प्रायशः सन्निपातेन दृष्टा पञ्चविधो ज्वरः सन्निपाते तु यो भूयान् स दोषा परिकीर्तिताः ऋत्वहोरात्रदोषाणां मनसश्रबलाबलात् कालमर्थवशाश्चैव ज्वरस्तं तं प्रपद्यते गुरुत्वं दैन्यम् उद्वेगा सदनं छर्दरोचकौ रसस्थिते बहिस्तापा सङ्गमर्दो विजृम्भणं रक्तोष्णापीडकास्तृष्णा सरक्तं श्रीवनं मुहुः दाहराग्भ्रम मद प्रलापा रक्तसंस्थिते अन्तर्दाह सतुत्मोहा सग्लानि सृष्टविटक्ता दुर्गन्ध्यं गात्रविक्षेपो ज्वरे मांसस्थिते भवेत् स्वेदस्तीव्रा पिपासा च प्रलापो वम्यभीक्ष्णशाः स्वगन्धास्य सहत्वं च मेधस्ते ग्लान्यरोचकौ विरेकवमने चोभे सस्ति भेदन् प्रकूजनं विक्षेपणं च गात्राणां श्वासश्च अस्ति गते ज्वरे हिक्काश्वासस्तथाकाशस्तमसश्च अतिदर्शनं मर्मच्छेदो बहिः शैत्यं दाहो अन्तश्चैव मज्जगे शुक्रस्थानगता शुक्रं मोक्षं कृत्वा विनाश्य च प्राणं वायवग्निसोमेश्च सार्धं गच्छत्यसौ विभुः रसरक्ताश्रिता साध्यो मेदो मांसगतश्रयाः अस्ति मज्जागता कृच्छा शुक्रस्थो नैव सिद्ध्यति हेतुभिर्लक्षणैश्च उक्ताः पूर्वम् अष्टविधो ज्वरः स मासेनोपदिष्टस्य व्यासताः शृणुस्लक्षणं शिरोरुपर्वणां भेदो दाहो रोम्णां प्रहर्षणं कण्ठास्य शोषो वमथुस्तृष्णा मूर्छा भ्रमोरुचिः स्वप्ननाशो अतिवाक्जृम्भा वातपित्तज्वराकृतिः शीतको गौरवं तन्द्रास्तैमित्यं पर्वणां चरु शिरोग्रहप्रतिशाया कासस्वेदप्रवर्तनं सन्तापो मध्यवेकश्रवातश्लेष्मज्वराकृतिः मुहुर्दाहो मुहुर्शीतं स्वेदस्तम्भो मोहकासोरचस्तृष्णा श्लेष्मपित्तप्रवर्तनं लिप्ततिक्ता सदा तन्द्रा श्लेष्मपित्तज्वराकृतिः इत्येते द्वन्द्वजः प्रोक्ताः सन्निपातज उच्यते सन्निपातज्वरस्योर्ध्वं त्रयोदशविधस्य हि प्राक्सूत्रितस्य वक्ष्यामि लक्षणं वै पृथक् पृथक् भ्रमपिपासा दाहश्च गौरं शिरसोऽतिरुक् वातपित्तोल्बणे विद्यात् लिङ्गं मन्दकफे ज्वरे शैत्यं कासुरुचिस्तन्द्रा पिपासा दाहरुक्व्यथाः
वातश्लेष्मोल्बने व्याधौ लिङ्गं पित्तावरे विदुः छर्दि शैत्यं मुहुर्दाहस्तृष्णा मोहस्ति वेदना मन्दवाते व्यवस्यन्ति लिङ्गं पित्तकफोल्बने सन्ध्यस्ति शिरसः शूलं प्रलापो गौरवं भ्रमः वातोल्बने स्याद्यनुगे तृष्णा कण्ठास्य शुष्कता रक्तविन्मूत्रता दाह स्वेदस्त्रुर्बलसंशयाः मूर्छा चेति त्रिदोषे स्यात् लिङ्गं पित्ते गरीयसि आलस्य रुचिरुल्लास दाहवम् वम्यरतिभ्रमैः कपोलवनं सन्निपातं तन्द्राकाशेन चादिशेत् प्रतिष्ठाच्छर्दिरालस्यं तन्द्रारुच्यग्निमार्दवं हीनवाते पित्तमध्ये लिङ्गं श्लेष्माधिके मतं हरिद्रमूत्रनेत्रत्वं दाहस्तृष्णाभ्रमो रुचिः हीनवाते मध्यकफे लिङ्गं पित्ताधिके मतं शिरोरुग्वेपतु श्वासा प्रलापश्छर्दिरोचकौ हीनपित्ते मध्यकफे लिङ्गं स्यात् मारुताधिके शीतको गौरवं तन्द्रा प्रलापो अस्ति शिरोतिरुक् हीनपित्ते वातमध्ये लिङ्गं श्लेष्माधिके विदुः श्वासकाशप्रतिश्चायो मुखशोषो अतिपार्श्वरुक् कफहीने पित्तमध्ये लिङ्गं वाताधिके मतं वर्चो भेदोऽग्निदौर्बल्यं तृष्णा दाहोचिर्भ्रमाः कफहीने वातमध्ये लिङ्गं पित्ताधिके विदुः सन्निपातज्वरस्योर्ध्वम् अतो वक्ष्यामि लक्षणं क्षणे दाह क्षणे शीतम् अस्ति सन्धि शिरोरुजा सस्रावे कलुषे रक्ते निर्भुग्ने चापि दर्शने सस्वनौ सरुजौ कर्णौ कण्ठशुकेरिवावृतः तन्द्रामोहा प्रलापश्चकाशाश्वासो अरुचिर्भ्रमः परिदग्धाखरस्पर्शा जिह्वा स्रस्ताङ्गता परं ष्ठीवनं रक्तपित्तस्य कफेन उन्मिश्रितस्य च शिरसोलोठनं तृष्णा निद्रा नाशोरुदिव्यता स्वेदमूत्रपुरुषाणां चिराद्दर्शनमल्पशाः कृशत्वं नतिगात्राणां प्रततं कण्ठकूजनं कोठानां शावरक्तानां मण्डलानां च दर्शनं मुखत्वं श्रुतसाम्पाको गुरुत्वम् उदरस्य च चिरातपाकश्च दोषाणां सन्निपातज्वराकृतिः दोषे विबद्धे नष्टे अग्नौ सर्वसम्पूर्णलक्षणाः सन्निपातज्वरोऽसाध्याः कृच्छ्रसाध्यास्ततो अन्यथा निदाने त्रिविधा प्रोक्ता या पृथग्ज्वराकृतिः संसर्गसन्निपातानां तया चोक्तं स्वलक्षणम् आगन्तुरष्टमो यस्तु स निर्दिष्टश्चतुर्विधः अभिघात अभिषङ्गाभ्याम् अभिचार अभिशापताः शस्त्रलोष्टशाकाष्टमुष्ट्यरत्निर्तलद्विजैः तद्विधैश्रहते गात्रे ज्वरस्यादभिघातजाः तत्राभिघातजे वायुः प्रायो रक्तं प्रदूषयन् स व्यथाशोफ वैवर्ण्यं करोति स रुजं ज्वरम् कामशोकभयक्रोधै अभिषक्तस्य यो ज्वराः सोऽभिषङ्गाज्वरोऽज्ञेयो यश्च भूताभिषङ्गजाः कामशोकभयाद्वायुक्रोधात् पित्तं त्रयोमलः भूताभिषङ्गात् कुप्यन्ति भूतसामान्यलक्षणं भूताधिकारे व्याख्यातं तद् अष्टविधलक्षणं विषवृक्षानिलस्पर्शात् तथा अन्यैर्विषसम्भवैः अभिषक्तस्य च अप्याहुर्ज्वरम् एके अभिषङ्गजं चिकित्साया विषग्नेव स शमं लभते नरः अभिचार अभिशापाभ्यां सिद्धानां य प्रवर्तते सन्निपातज्वरो घोरा स विज्ञेया सुदुस्सहाः सन्निपातज्वरस्योक्तं लिङ्गं यत्तस्य तत्स्मृतं चित्तेन्द्रियशरीराणाम् अर्थयो अन्याश्च न एकशाः प्रयोगं त्वभिचारस्य दृष्ट्वा शापस्य च एव हि स्वयं श्रुत्वानुमानेन लक्ष्यते प्रशमेन वा वैविध्यादभिचारस्य शापस्य च तदात्मके यथा कर्मप्रयोगेण लक्षणं स्यात् पृथक्विधां ध्याननिश्वासबहुलं लिङ्गं कामज्वरे स्मृतं शोकजे बाष्पबहुलं त्रासप्रायं भयज्वरे क्रोधजे बहुसंरम्भं भूतावेशे त्वमानुषां मूर्छामोहमदग्लानिर्भूयिष्ठं विषसम्भवे केषाञ्चिद् येषां लिङ्गानां सन्तापो जायते पुरः पश्चात्तुल्यं तु केषाञ्चिद् येषु कामज्वरादिषु कामादिजानामुद्दिष्टं ज्वराणां यद्विशेषणं कामादिजानां रोगाणाम् अन्येषाम् अपि तत्स्मृतं मनस्यभिहिते पूर्वं कामाद्यैर्न तथा बलं ज्वरः प्राप्नोति वाताद्यैर्देहो यावत् न दुष्यति देहे च अभियत्रते ते पूर्वं वाताद्यैर्न तथा बलं ज्वरः प्राप्नोति कामाद्यैर्मनो यावत् न दुष्यति ते पूर्वं केवला पश्चात् निजैर्व्याधिमिश्रलक्षणाः हेत्व औषधविशिष्टाश्च भवन्त्या गन्तवो ज्वराः संसृष्टाः सन्निपतिताः पृथक् वा कुपितामलाः रसाख्यं धातुमन्वेत्य पक्तिं स्थानात् निरस्य च स्वेन तेनुष्मणा च एव कृत्वा देहोष्मणा बलं श्रोतांसि रुद्ध्वा सम्प्राप्ताः केवलं देहमुल्बनाः सन्तापम् अधिकं देहे जनयन्ति नरस्तदा भवत्य उष्णसर्वाङ्गो ज्वरितस्तेन चोच्यते स्रोतसां सन्निरुद्धत्वात् स्वेदन्ना नाधिगच्छति स्वस्थानात् प्रच्युते चाग्नौ प्रायस्वस्तरुणे ज्वरे अरुचिश्च विपाकश्च गुरुत्वम् उदरस्य च हृदयस्य विशुद्धिश्च तन्द्रा च आलस्यमेव च ज्वरो विसर्गि बलवान् दोषाणामप्रवर्तनं लालाप्रसैकुरुल्लासा शुत्नाशु विरसम्मुखम्
स्तब्धसुप्तगुरुत्वञ्च गात्राणां बहुमूत्रता न विजीर्णा न च ग्लानिर्ज्वरस्य आमस्य लक्षणं ज्वरवेगोऽधिकस्तृष्णा प्रलापश्वसनं भ्रमः मलप्रवृत्तिरुत्क्लेशाः पच्यमानस्य लक्षणं शुच्छामता लघुत्वञ्च गात्राणां ज्वरमार्दवं दोषप्रवृत्तिरष्टाहो निरामज्वरलक्षणं नवज्वरे दिवा स्वप्नस्थान अभ्यंग अन्नमैथुनं क्रोधप्रवात व्यायामान् कषायांश विवर्जयेत् ज्वरे लङ्घनमेव आदाव उपदिष्टं मृते ज्वरात् क्षयान् अनिलभ्य क्रोध कामशोक श्रमोद्भवात् लङ्घनेन क्षयं नीते दोषे सन्दुक्षिते अनले विज्वरत्वं लघुत्वञ्च शुच्चैवस्य उपजायते प्राणविरोधीनाञ्च एनं लङ्घनेन उपपादयेत् बलाधिष्ठानम् आरोग्यं यदर्थोऽयं क्रियाक्रमः लङ्घनं स्वेदनं कालो यवाग्वस्तिक्तको रसः पाचनान्यविपक्वानां दोषाणां तरुणे ज्वरे तृप्यते सलिलं चोष्णं दद्यात् वात कफज्वरे मध्योत्थे पैत्तिके च शीतलं तिक्तके श्रुतं दीपनं पाचनं चैव ज्वरघ्नम् उभयं हि तत् स्रोतसां शोधनं बल्यं रुचिस्वेदकरं शिवम् मुस्तपर्पटक उशिरचन्दन उदिच्च नागरैः श्रुतशीतं जलं दद्यात् पिपासा ज्वरशान्तये अनुत्क्लिष्टान् दोषाणाम् आमशय कफप्रधान अनुत्क्लिष्टान् दोषान् आमाशयस्थितान् बुद्ध्वा ज्वरकरान् काले वम्यानां वमनैर्हरेत् अनुपस्थित दोषाणां वमनं तरुणे ज्वरे हृद्रोगं श्वासमनाहं मोहं च जनयेत् भृशं सर्वदेहानुगासामा धातुस्था असुरनिर्हराः दोषाफलानाम् आमानां स्वरसा इव सात्ययाः वमितं लङ्घितं काले यवागुभिरुपाचरेत् यथा स्व औषधसिद्धाभिर्मण्डपूर्वाभिरादिताः यावज्ज्वरमृदुभावात् षडहं वा विचक्षणः तस्य अग्निर्दीप्यते ताभिः समिद्भ्येव पावकाः ताश्रभेषजसंयोगात् लघुत्वाच्च अग्निदीपनाः वातमूत्रपुरीषाणां दोषाणां च अनुलोमनाः स्वेदनाय द्रव उष्णत्वात् द्रवत्वात् त्रुट्प्रशान्तये आहारभावात् प्राणाय सरत्वात् लाघवाय च ज्वरघ्नयो ज्वरसात्म्यत्वात् तस्मात् पेयाभिरादिताः ज्वर अनुपचरेत् धीमान् नृते मध्यसमुत्थितात् मदात्ये मध्यनित्ये ग्रीष्मे पित्तकफादिके ऊर्ध्वगे रक्तपित्ते च यवागुरुण हिताज्वरे तत्र तर्पणम् एव अग्रे प्रयोज्यं लाजसक्तुभिः ज्वरापयैः फलरसैर्युक्तं स मधुशर्करं तदस्सात्म्यबलापेक्षी भोज्ये जीर्ण तर्पणं तनुना मुद्गयूषेण जाङ्गलानां रसेन वा अन्नकालेषु चाप्यस्मै विधेयं दन्तधावनं यस्य वक्ररसस्तस्माद्विपरीतं प्रियञ्च यत् तदस्य मुखवैषद्यं प्रकाङ्क्षा च अन्नपानयोः धत्ते रसविशेषाणाम् अभिज्ञत्वं करोति यत् विशोध्य द्रुमशाखाग्रैरस्यं प्रक्षाल्य च सकृत् मस्त्वेक्षुरसं मद्यार् यथा आहारम् अवाप्नुयात् पाचनं शमनीयं वा कषायं पायेद्भिषक् ज्वरितं षडहयति ते लघुवन्न प्रतिभोजितम् स्तभ्यन्तेन विपच्यन्ते कुर्वन्ति विषमज्वरं दोषाबद्धा कषायेन स्तम्भितत्वात् तरुणे ज्वरे न तु कल्पनम् उद्दिश्य कषाय प्रतिषिध्यते यः कषाया स्यात् स वर्जयेस्तरुणे ज्वरे यूषै अम्लै अनम्लैर्वा जाङ्गलैर्वा रसैर्हितैः दशाहं यावद् अश्नीयात् लघुवन्नं ज्वरशान्तये अत ऊर्ध्वं कफे मन्दे वातपित्तोत्तरे ज्वरे परिपक्वेषु दोषेषु सर्पिष्पाणं यथामृतं निर्दिशाहम् अपि ज्ञात्वा कफोत्तरमलङ्घितं न सर्पि पायेद्वैद्यैः कषायस्थम् उपाचरेत् यावत् लघुत्वादशनं दद्यात् मांसरसेन च बलं ह्यलं निग्रहाय दोषाणां बलकृच्च दाहतृष्णापरितस्य वातपित्तोत्तरं ज्वरं बद्धप्रच्युतदोषं वा निरामं पयसा जयेत् क्रियाभिराभिर्प्रशमं न प्रयाति यदा ज्वरः अक्षीणबलमांसाग्रेः शमयेत्तं विरेचनैः ज्वरक्षीणस्य नहितं वमनं विरेचनं कामं तु पयसा तस्य निरुहैर्वा हरेत्मलान् निरुहो बलम् अग्निं च विज्वरत्वं मृदुं रुचिं परिपक्वेषु दोषेषु प्रयुक्ता शीघ्रमावहेत् पित्तं वा कफपित्तं वा पित्ताशयगतं हरेत् स्रंसनं त्रिन्मलान् बस्तिर्हरेत् पक्वाशयस्थितान् ज्वरे पुराणे संक्षिणे कफपित्ते दृढाग्नयेः वृक्षबद्धपुरुषाय प्रदद्यात् अनुवासनं गौरवैशिरसशूले विबद्धेषु इन्द्रियेषु च जीर्णज्वरे रुचिकरं कुर्यात् मूर्धविरेचनम् अभ्यङ्गांशप्रदेहांश परेशेकावगाहने विभज्य शीतुष्णकृतं कुर्यात् जीर्णे ज्वरेभिषक् तैहाशु प्रशमं याति बहिर्मार्गगतो ज्वरः लभन्ते सुखमङ्गानि बलं वर्णश्च वर्धते धूपण अंजनयोगे च यान्ति जीर्णज्वराशमं त्वग्मात्रशेषा येषां च भवत्या आगन्तुरन्वयाः
इति क्रियाक्रमासिद्धो ज्वरग्ना सम्प्रकाशितः येषां त्वेषक्रमस्तानि द्रव्यान् ऊर्ध्वम् अतः शृणु रक्तशाल्यादया शस्ता पुराणा षष्टिकैः स यवाग्वोदनलाजार्थे ज्वरितानां ज्वरापहाः लाजपेयां सुखजरां पिप्पली नागरे श्रुतां पिबेज्वरे ज्वरहरां शुद्ध्वान् अल्पाग्निराधिताः अम्लाभिलाषितामेव दाडिमाम्लां स नागराम् सृष्टविपैत्तिको वात शीता मधुयुतां पिबेत् पेयां रक्तशालीनां पार्श्वबस्ति शिरोरुजि श्वदंष्टकण्टकारिभ्यां सिद्धां ज्वरहरां पिबेत् ज्वरातिसारि पेयां वा पिबेत् साम्लं श्रुतां नराः पृश्निपर्णिबलाबिल्व नागर उत्पलधान्यकैः श्रुतां विदारिगन्धाद्दैर्दीपनिं स्वेदनिं नरः काशी श्वासी च हिक्की च यवागुं ज्वरिता पिबेत् पिबद्दवर्चा स यवां पिप्पल्य अमलकैः श्रुतां सर्पिष्मती पिबेत् पेयां ज्वरि दोषानुलोमनिम् कोष्ठे विबद्धे सरुजि पिबेत् पेयां श्रुतां ज्वरि मृद्विका पिप्पलिमुल्चव्य अमलकनागरैः पिबेत् स बिल्वां पेयां वा ज्वरे स परिकर्तिके बलावृक्ष अम्लकोलाम्ल कलशी धावनी श्रुताम् अस्वेदननिद्रस्तृष्णार्ताः पिबेत् पेयां स शर्करां नागर अमलकैः सिद्धां घृतभृष्टां ज्वरापः मुद्गान् मसुरांशनकान् कुलत्थान् समकुष्टकान् यूषार्थे यूषसात्म्यानां ज्वरितानां प्रदापयेत् पटोलपत्रं सफलं कूलकं पापचेलिकं कर्कोटकं कठिल्यं च विद्याशाकं ज्वरे हितं लावान् कपिञ्जलान् हीनांश चकोरान् उपचक्रकान् कुरंगान् कालपृच्छांश्च हरिणानान् पृषताश्चनान् प्रदद्यात् मांससात्म्याय ज्वरिताय ज्वरापहान् ईषद अम्ल अनाम्लान् वा रसान् काले विचक्षणः कुकुटांश मयूरांश तित्तिरक्रौञ्चवर्तकान् गुरुष्णत्वात् न शंसन्ति ज्वरे केचित् चिकित्सकाः लङ्घनेन अनिलबलं ज्वरे यद्यधिकं भवेत् भिषगात्र विकल्पज्ञो दद्यात् तानपि कालवित् घर्माम्बुचनुपानार्थं तृषिताय प्रदापयेत् मद्यं वा मद्यसात्म्याय यथा दोषं यथा बलं गुरुष्णस्निग्धमधुरान् कषायांश नवज्वरे आहारान् दोषपक्त्यर्थं प्रायशः परिवर्जयेत् अन्नपानक्रमासिद्धो ज्वरग्ना सम्प्रकाशितः अथ ऊर्ध्वं प्रवक्ष्यन्ते कषाया ज्वरनाशनाः पाक्यं शीतकषायं वा मुस्तपर्पटकं पिबेत् सनागरं पर्पटकं पिबेद् वा स दुरालवं किराततिक्तं मुस्तं उडुचि विश्वभेषजं पाठामुशिरं सौदिच्यं पिबेद् वा ज्वरशान्तये ज्वरग्नादीपनाश्चयेते कषाया दोषपाचनाः तृष्णारुचि प्रशमना मुखवैरस्य नाशनाः कलिंगकापटोलस्य पत्रं कटुकरोहिणी पटोलसारि वामुस्था पाठा कटुकरोहिणी निम्बपटोलस्त्रिफला मृद्विका मुस्तवत्सको किराततिक्तम् अमृता चन्दनं विश्वभेषजं गुरुच्चमलकं मुस्तम् अर्धश्लोकसमापनाः कषाया शमयन्त्याशु पञ्च विधाञ्ज्वरान् सन्ततं सतत अन्यद्युष्कतृतीयचतुर्थकान् वत्सक आरग्वधौ पाठां षड्ग्रन्थां कटुरोहिणीं मूर्वां सतिविशां निम्बं पटोलं धन्वयासकं वचां मुस्तं उशिरं च मधुकं त्रिफलां बलं पाक्यं शीतकषायं वा पिबेत् ज्वरहरं नरः मधुकमुस्त मृद्विका काश्मर्याणि परुषकं त्रायमाणाम् उशिरं च त्रिफलां कटुरोहिणीं पीत्वा निशिस्तितं जन्तुर्ज्वरात् शीघ्रं विमुच्यते जात्या अमलकमुस्तानि तद्वद्धन्वयासकं विबद्धदोषो ज्वरिता कषायं स गुडं पिबेत् त्रिफलां त्रायमाणां च मृद्विकां कटुरोहिणीं पित्तश्लेष्महरस्त्वेष कषायो हि अनुलोमिकाः त्रिवृता शर्करायुक्ताः पित्तश्लेष्मज्वरापहाः बृहत्युवत्सकं मुस्तं देवदारुमहौषधं कोलवल्ली च योगोऽयं सन्निपातज्वरापः षटिपुष्करमूलं च व्याघ्रीशृङ्गी दुरालभा गुडुचि नागरं पाठा किरातं कटुरोहिणी एष षट्टादिको वर्गा सन्निपातज्वरापः कास रुद्ग्रह पार्श्वार्थी श्वासतन्द्रासु शस्यते बृहत्योपौष्करं भारंगी षटिशृङ्गी दुरालभा वत्सकस्य च बीजानि पटोलं कटुरोहिणी बृहत्यादिर्गणा प्रोक्ता सन्निपात ज्वरापहाः कासादिषु च सर्वेषु दद्यात् स उपद्रवेषु च कषायाश्च यवाग्वश्च पिपासा ज्वरनाशनाः निर्दिष्टा भेषजाध्याये भिषक्तान् अपि योजयेत् ज्वरः कषायैर्वमनैः लङ्घनैर्लघुभोजनैः रुक्षस्य येन शाम्यन्ति सर्पिस्तेषां भिषक्जितं रुक्षं तेजोज्वरकरं तेजसा रुक्षितस्य च यस्यादनुबलो धातु स्नेहबधाय स अनिलाः कषाया सर्व एव एते सर्पिषा सह योजिताः प्रयोज्या ज्वरशान्त्यर्थम् अग्निसन्दूक्षणा शिवाः पिप्पल्यश्चन्दनं मुस्तम् उशिरं कटुरोहिणी कलिङ्गास्तामलकी सारी वा अतिविषा स्थिरा द्राक्षामलकबिल्वानि त्रायमाणानि दिग्दिका सिद्धमेतेर्घृतं सद्यो जीर्णज्वरम् अपोहति क्षयं कासं शिरशूलं पार्श्वशूलं हलीमकम् अंसाभितापम् अग्निं च विषमं सन्नियच्छति
वासां गुरुचिं त्रिफलां त्रायमाणां यवासकं पक्त्वा तेन कषायेन पयसा द्विगुणेन च पिप्पलिमुस्तमृद्विका चन्दनोत्पलनागरैः कल्कीकृतैश्च घृतं जीर्णज्वरापहम् बलांश्वदंष्टां बृहतीं कलसीं धावनीं स्थिरां निम्बं पर्पटकं मुस्तं त्रायमाणां दुरालभां कृत्वा कषायं पेष्यार्थे दद्यात् आमलकं द्राक्षां पुष्करमूलं च मेदामलकानि च घृतं पयश्च तत्सिद्धं सर्पिर्ज्वरहरं परं क्षयकाशशिरशूलपार्श्वशूलांसतापनोत् ज्वरिभ्यो बहुदोषेभ्य ऊर्ध्वं च अधश्च बुद्धिमान् तद्यात् संशोधनं काले कल्पे यद् उपदेक्ष्यते मदनं पिप्पलिभिर्वा कलिङ्गेर्मधुकेन वा युक्तम् उष्णाम्बुनापेयं वमनं ज्वरशान्तये क्षोद्राम्बुना रसेन क्षोरथवा लवणाम्बुना ज्वरे प्रच्छ्रदनं शस्तं मद्येर्वा तर्पणेन वा मृद्विकामलकानां वा रसं प्रस्कन्दनं पिबेत् रसम् अमलकानां वा घृतभृष्टं ज्वरापहं लीयाद्वा त्रैवृतं चूर्णं संयुक्तं मधुसर्पिषा पिबेद्वा शोद्रमावाप्य सघृतं त्रिफलारसम् आरग्वधन् वा पयसा मृद्विकाणां रसेन वा त्रिभृतां त्रायमाणां वा पयसा ज्वरिता पिबेत् ज्वराद्विमुच्यते पीत्वा मृद्विकाभिः सहाभयां पयोनुपानम् उष्णं वा पीत्वा द्राक्षारसं नरः कासात् श्वासात् शिरश्शूलात् पार्श्वशूलात् चिराज्वरात् मुच्यते ज्वरिता पीत्वा पञ्चमूली श्रुतं पयः एरण्डमूलोत्कृतितं ज्वरात् सर्पीरकर्तिकात् पयो विमुच्यते पीत्वा तद्बिल्वशलाटुभिः त्रिकण्टकबलाव्याघ्री गुडनागरसाधितां वर्चो मूत्रविबन्धघ्नं शोफज्वरहरं पयः सनागरं समृद्विकं सघृतशोदरशर्करं श्रुतं पयः सखर्जुरं पिपासा ज्वरनाशनं चतुर्गुणेन अम्बसा वा श्रुतं ज्वरहरं पयः धारोष्णं वा पय सद्यो वातपित्तज्वरं जयेत् जीर्णज्वराणां सर्वेषां पयप्रशमनं परं पेयं तद् उष्णं शीतं वा यथासन् भेषजैः श्रुतम् प्रयोजयेज्वरहरत् निरुहान् सानुवासनान् पक्वाशयगते दोषे वक्ष्यन्ते ये च सिद्धिषु पटोल अरिष्टपत्राणि स उशिरचतुरङ्गुलाः हरिबेरं रोहिणीं तिक्ताश्वदंष्ट्रा मदनानि च स्थिरा बला च तत्सर्वं पयस्य अर्धोदके श्रुतं शिरावशेषं निर्यूहं संयुक्तं मधुसर्पिषा कल्केर्मदनमुस्तानां पिप्पल्या मधुकस्य च वत्सकस्य च संयुक्तं बस्तिं दद्याज्वरापहं शुद्धे मार्गे ऋते दोषे विप्रसन्नेषु धातुषु गताङ्गशूलो लघ्वङ्गाः सद्यो भवति विज्वराः आरग्वदम् उशिरञ्च मदनस्य फलं तथा सस्ताः पर्णिश्चैव यूहम् उपकल्पयेत् प्रियङ्गुर्मदनं मुस्तं शताभा मधुयष्टिका कल्का सर्पिगुडा शोदनं ज्वरग्नो बस्तिरुत्तमाः गुरुचिं त्रायमानाञ्च चन्दकं मधुकं वृषं स्थिरां बलां पृश्निपर्णिं मदनं चेति साधयेत् रसं जाङ्गलमांसस्य रसेन सहितं विषक् पिप्पलिफलमुस्तानां कल्केन मधुकस्य च ईषत्सलवनं युक्त्या निरुहं मधुसर्पिषा ज्वरप्रशमनं दद्यात् बलस्वेदरुचिप्रदं जीवन्तीं मधुकं मेदां पिप्पलिं मदनं वचां रुद्धिं रास्नां बलां विश्वशतपुष्पां शतावरीं पिष्ट्वा क्षीरं जलं सर्पितैलं च विपचेद्भिषक् आनुवासनिकं स्नेहम् एतं विद्याज्वरापहं पटोलपीचुमरदाभ्यां गुरुच्या मधुकेन च मदनैश्च श्रुता स्नेहो ज्वरघ्नम् अनुवासनं चन्दनागुरुकाश्मर्य पटोल मधुकोत्पलैः सिद्धस्नेहो ज्वरहरा स्नेहबस्ति प्रशस्यते यदुक्तं भेषजाध्याये विमाने रोगभेषजे शिरोविरेचनं कुर्याद्युक्तिज्ञस्त्वज्वरापहम् यच्चनावनिकं तैलं यश्च प्राग्धूमवर्तयाः मात्राशिति ये निर्दिष्टाः प्रयोज्यास्ता ज्वरेष्वपि अभ्यङ्गाश्च प्रदेहांश्च परिष्वेकांश कारयेत् यथा अभिलाषं शीतोष्णं विभज्य द्विविधं ज्वरं सहस्रधौतं सर्पिर्वा तैलं वा चन्दनादिकं दाहज्वरप्रशमनं दद्यात् अभ्यञ्जनं भिषक् अथ चन्दनाद्यं तैलम् उपदेक्षामः चन्दन भद्र श्री कालानुसार्य कालीयक पद्मापद्मक उशिर सारिवा मधुक प्रपौंडरिक नागपुष्प उदिच्य वन्यपद्मोत्पल नलिन कुमुद सौगंधिक पुंडरिक शतपत्र बिस मृणाल शालुक शैवाल कशेरुका अनंता कुशकाश इक्षुदर्भ शरनल शाली मूल जंबू वेतस वाणीर गुंद्रा ककुभा सना श्वकर्ण स्यंदन वातपोथ शालताल धवती तिनिश खदीर कदर कदंब काश्मर्य फल सर्ज प्लक्ष वट कपितन उदुंबराश्वत्थ न्यग्रोध धातकी दुर्वे उत्कट शृंगाटक मंजिष्ठा ज्योतिषमती पुष्कर बीज क्रौंचादन बदरी कोविदार कदली संवर्त कारिष्ट शतपर्वा शीतकुंभिका शतावरिश्च पर्णिश्च वणी महाश्रावणी रोहिणी शीतपाक्योदन पाकी काला बलापयस्या विदारी जीवकर्षवक मेधा महामेधा मधुर
मधुर ऋष्य प्रोक्ता तृणशून्य मोचरसा अटरूषक बकुल कुटज पटोल निंब शाल्मली नारिकेल खर्जूर मृद्विका प्रियाल प्रियंगु धन्वन आत्मगुप्ता मधुका नाम अन्येषांच शीतवीर्याणां यथा लाभम औषधानां कषायं कारयेत तेन कषायेन द्विगुणितपयसा तेषामेव च कल्केन कषाय अर्धमात्रं मृद्वग्निना साधयेत् तैलम् एतत् तैलम् अभ्यङ्गात् सद्यो दाहज्वरम् अपनयति एतैरेव च औषधैः श्लक्ष्णपिष्टैः सुशीतैः प्रदेहं कारयेत् एतैः एव च श्रुतशीतं सलिलम् अवगाह परिषेकार्थं प्रयुञ्जित इति चन्दनाद्यं तैलम् मध्वारनाल क्षीर दधि घृत सलील सेक अवगाहास्त्र सद्यो दाहज्वरम् अपनयन्ति शीतस्पर्शत्वात् भवन्ति चात्र पौष्करेषु सुशीतेषु पद्मोत्पलदलेषु च कदलीनाञ्च पत्रेषु क्षोमेषु विमलेषु च चन्दन उदकशीतेषु शीते धारागृहे पिवा हिमाम्बुसिक्ते सदने दाहार्ता संविशेत् सुखं हेमशङ्खप्रवालानां मणीनां मौक्तिकस्य च चन्दन उदकशीतानां संस्पर्शाणुरसान् स्पृशेत् स्नग्भिर्नीलोत्पलैः पद्मैर्व्यजनैर्विविधैरपि शीतवात वहिर्व्यञ्जेत् चन्दन उदकवर्षिभिः नद्यस्तडागा पद्मिन्यो रुदाश्च विमलोदकाः अवगाहे हिता दाह तृष्णाग्लानि ज्वरापहाः प्रिया प्रदक्षिणाचारा प्रमदाश्चन्दनोक्षिताः सान्त्वयेहुः परैः कामैर्मणिमौक्तिकभूषणाः शीतानि चन्नपानानि शीतानि उपवनानि च वायवश्चन्द्रपादाश्च शीता दाह ज्वरापहाः अथ उष्ण अभिप्रायिणां ज्वरितानाम् अभ्यङ्गादीन् उपक्रमाणु उपदेक्ष्यामः अगुरु कुष्ठ तगर पत्र नलद शैलेय ध्यामक हरेणुक स्थौणेयक क्षेमक एला वरांगदल पुरत मालपत्र भूतिक रोहिष सरल शल्लकी देवदारवम अग्निमंथ बिल्व शोनाक काश्मर्य पाटला पुनर्नवा वृश्चिर कंटकारी बृहती शालपर्णी कृष्णिपर्णी माशपर्णी मुद्गपर्णी गोक्षूरक एरंड शोभांजन वरुण अर्क चीर बिल्व तिलवक शटी पुष्कर मूल गंडीर उरुबुक पत्तूर अक्षिव अश्मांतक शिग्रु मातुलुंग पीलुकमूल पर्णी तिलपर्णी पिलुपर्णी मेषशृंगी हिंस्रा दंतशठैरावत कभल्लातका स्फोतका अंडीर आत्मजय केशिका रंज धान्यक अजमोदा पृथ्विका सुमुख सुरस कुठेरक कालमालक पर्णास क्षभक फणिज्य कभुस्तृण शृंगवेर पिप्पली सर्षप अश्वगंधा रासना रुहारोहा वचा बला तिबला गुडुची शतपुष्पा शीतवल्लीना कूलीगंधना कुलीश्वेता ज्योतिष्मती चित्रकाध्यंडा आम्लचांगेरिति तिलबदर कुलत्थ माशानाम् एवं विधानां नेषां च उष्णवीर्याणां यथालाभम् औषधानां कषायं कारयेत् तेन कषायेन तेषामेव च कल्केन सुरासौविरक तुषोदक मैरेय मेदक दधिमण्ड अर्नालकट्वर प्रतिविनीतेन तैलपात्रं विपाचयेत् तेन सुखोष्णेन तैलेन उष्ण अभिप्रायिणां ज्वलितम् अभ्यञ्जयात् यथा शीतज्वरः पश्याम्यति एतैः एव च औषधैः श्लक्ष्णपिष्टैः सुखोष्णैः प्रदेहं कारयेत् एतैः एव च श्रुतं सुखोष्णं सलिलम् अवगाहनार्थं परिषेकार्थं च प्रयुञ्जित शीतज्वरप्रशमनार्थम् इति अगुर्वाद्यं तैलं भवन्ति चात्र त्रयोदशविधा स्वेदाध्याये निदर्शितः मात्रा कालविधा युक्ता स च शीतज्वरापः सा कुटी तच्च शयनं तच्च अवच्छादनं ज्वरं शीतं प्रशमयन्ताशु धूपाश्च गुरुजाघनः च रूपचीत गात्रश्च तरुण्यो यौवनुष्मणा आश्लेषच्छमयद्याशु प्रमदा शिशिरज्वरं स्वेदनानि अन्नपानानि वातश्लेष्महराणि च शीतज्वरं जयन्त्याशु संसर्ग बलयोजनात् वातजे श्रमजे चैव पुराणे क्षतजे ज्वरे लङ्घनं न हितं विद्यात् शमने स्थानोपाचरेत् विक्षिप्यामय आमाशय उष्माणं यस्माद्वत्वारसं नृणां ज्वरं कुर्वन्ति दोषास्तु हीयते अग्निबलं ततः यथा प्रज्वलितो वह्निः स्थाल्याम् इन्धनवान् अपि न पचत्योदनं सम्यक् अनिलप्रेरितो बहिः पक्तिस्थानात् तथा दोषैः उष्माक्षिप्तो बहिर्नूनां
न पचत्यभ्यवृतं कृच्छ्रात् पचति वा लघु अतो अग्निबलरक्षार्थं लङ्घनादिक्रमोहितः सप्ताहेन हि पच्यन्ते सप्तधातुगतामला निरामश्चप्यतः प्रोक्ता ज्वरे प्रायोऽष्टमेहनि उदीर्णदोषस्तु अल्प अग्निश्चरण गुरुविशेषता मुच्यते सहसा प्राणैश्चिरं क्लिश्यति वानरः एतस्मात् करणाद्विद्वान् वातिकेऽप्यादितो ज्वरेनाति गुरुवती वा स्निग्धं भोजयेत् सहसा नरं ज्वरे मारुतजे त्वादावन अपेक्षामि हि क्रमं कुर्यात् निरनुबन्धानाम् अभ्यङ्गादीन् उपक्रमान् पायित्वा कषायं च भोजयेत् रसभोजनं जीर्णज्वरहरं कुर्यात् सर्वशश्चरपि उपक्रमं श्लेष्मलानां वातानां ज्वरो अनुष्णा कफादिकः परिपाकं न सप्ताहेनपि याति मृदुष्मणां तं क्रमेण यथोक्तेन लङ्घन अल्पशनादिना आदशाहम् उपक्रम्य कषायाद्दैरुपाचरेत् सामाय्ये च कफजा कफपित्तज्वराश्रये लङ्घनं लङ्घनयोक्तं तेषु कार्यं प्रति वमनैश्रभिरेकैश्र बस्तिभिश्र यथाक्रमं ज्वर अनुपचरेत् धीमान् कफपित्तानिलोद्भवान् संसृष्टान् सन्निपतितान् बुद्ध्वा तरतमैः समयैः ज्वरान् दोषक्रमापेक्षे यथोक्तैरौषधैर्जयेत् वर्धनेन एकदोषस्य क्षपणेन उच्छ्रितस्य वा कफस्थानानुपूर्व्या वा सन्निपातज्वरं जयेत् सन्निपातज्वरस्यान्ते कर्णमूले सुदारुणाः शोथ सञ्जायते तेन कश्चिदेव प्रमुच्यते रक्तावसेचनैः शीघ्रं सर्पिष्पाणश्च्युतं जयेत् प्रदेहैः कफपित्तघ्नैर्नावनेकबलग्रहैः शीत उष्णस्निग्धरुक्षाद्यैर्ज्वरो यस्य न शाम्यति शाखानुसारी रक्तस्य स ओसेकात् प्रशाम्यति विसर्पेणाभिघातेन यश्च विस्फोटकैर्ज्वरः तत्रादौ सर्पिशापानं कफपित्तोत्तरो न चेत् दौर्बल्यात् देहधातूनां ज्वरो जीर्णो अनुवर्तते बल्लैः संबृहणैस्तस्मात् आहारेतम् उपाचरेत् कर्म साधारणं जय्यात् तृतीयक चतुर्थकौ आगन्तुरनुबन्धो हि प्रायशो विषमज्वरे वातप्रधानं सर्पिर्भिर्बस्तिभिः स अनुवासनैः स्निग्ध उष्णैरन्नपानैश्च शमयेद् विषमज्वरं विरेचनेन पयसा सर्पिषा संस्कृतेन च विषमं तिक्तशीतैश्च ज्वरं पित्तोत्तरं जयेत् वमनं पाचनं वृक्षम् अन्नपानं विलङ्घनं कषाय उष्णं च विषमे ज्वरे शस्तं कफोत्तरे योगा परा प्रवक्ष्यन्ते विषमज्वरनाशनाः प्रयोक्तव्यामतिमता दोषादीन् प्रविभज्यते सुवासमण्डापानार्थे भक्षार्थे चरणायुधाः तित्तिरिश्च मयूरश्च प्रयोज्या विषमज्वरे पिबेद्वा षट्फलं सर्पिरभयं वा प्रयोजयेत् त्रिफलाया कषायन् वा उडुच्चारसमेव वा निलिन्नीम् अजगन्धाञ्च त्रिवृत्तां कटुरोहिणीं पिबेज्वर आगमे युक्त्या स्नेहस्वेदोपपादिताः सर्पिषो महतीं मात्रां पीत्वा वा छर्दयेत् पुनः उपयुज्य अन्नपानं वा प्रभूतं पुनरुल्लिखेत् सान्नं मद्यं प्रभूतं वा पीत्वा स्वप्याज्वरागमे आस्थापनं यापनं वा कारयेत् विषमज्वरे पयसा वृषदंशस्य शकृद्वा तथा पिबेत् वृषस्य दधिमण्डेन सुरया वाससेन्दवं पिप्पल्यस्त्रिफलायाश्च दध्नतक्रस्य सर्पिषाः पञ्चगव्यस्य पयसा प्रयोगो विषमज्वरे रसोणस्य सतैलस्य प्राग्भक्तम् उपसेवनं मेद्यानाम् उष्णवीर्याणाम् आमिषाणां च भक्षणं हिङ्गुतुल्या तु वैयाघ्रिवसानस्यं ससेन्दवा पुराणसर्पिसिंहस्य वसा तद्वत् ससेन्दवा सेन्दवं पिप्पलिनां च तण्डुला समनशिला नेत्राञ्जनं तैलपिष्टं शस्यते विषमज्वरे पलङ्कशानिम्बपत्रं वजाकुष्ठं हरितकी सर्षपाशयवा सर्पिर्धूपनं ज्वरनाशनं ये धूमा धूपनं यच्च नावनं च अञ्जनं च यत् मनोविकारे कार्यं तद् विषमज्वरे मणिनामौषधीनां च मङ्गल्याणां विषस्य च धारणाद्गदानां च सेवनान्न भवेत् ज्वरः सोमं सानुचरं देवं समातृगणम् ईश्वरं पूजयन् प्रयता शीघ्रं मुच्यते विषमज्वरात् विष्णुं सहस्रमूर्धानं चराचर पतिं विभुं स्तुवन्नामसहस्रेण ज्वरान् सर्वान् अपोहति ब्रह्माणम् अश्विनाम् इन्द्रं हूतभक्षं हिमाचलं गङ्गां मरुद्गणाश्चेष्ट्या पूजयञ्च यति ज्वरान् भक्त्या मातु पितुश्चैव गुरूणां पूजनेन च ब्रह्मचर्येण तपसा सत्येन नियमेन च जपहोमप्रदानेन वेदानां श्रवणेन च ज्वरात् विमुच्यते शीघ्रं साधूनां दर्शनेन च ज्वरे रसस्ते वमनम् उपवासं च कारयेत् सेकप्रदेहो रक्तस्ते तथा संशमनानि च विरेचनं च सोपवासाः मांसमेधस्थिते स्थितम् अस्ति मज्जागते देया निरुहा स अनुवासनाः शाप अभिचारात् भूतानाम् अभिषङ्गाच्च यो ज्वरः दैवव्यपाश्रयं तत्र सर्वम् औषधमिष्यते अभिघातात् ज्वरो नश्येत् पाणाभ्यङ्गेन सर्पिषाः रक्तावसेक्यैर्
मध्यैश्च सात्मेर्मांसरसोदनैः साणाहो मध्यसात्म्यानां मदिरारसभोजनैः क्षतानां व्रणितानां च क्षतव्रणचिकित्सया आश्वासेन इष्टलाभेन वायोप्रशमनेन च हर्षणैश्च शमं यान्ति कामशोकभयज्वराः काम्यैरर्थैर्मनोज्ञैश्च पित्तग्नैश्चापि उपक्रमैः सद्वाक्यैश्चैव शमं याति ज्वरः क्रोधसमुत्थितः कामात् क्रोधजरो नाशं क्रोधात् कामसमुद्भवः याति ताभ्याम् उमाभ्यां च भयशोकसमुत्थितः ज्वरस्य वेगं कालञ्च चिन्त्यञ्च वर्यते तु याः तस्येष्टेस्तु विचित्रैश्च विषयैर्नाशयेत् स्मृतिं ज्वरप्रमोक्षे पुरुषा कूजन्वमति चैष्टते श्वसनविवरणास्मिन्नाङ्गो वेपते लीयते मुहुः प्रलपत्य उष्णसर्वाङ्गाः शीताङ्गश्च भवत्यपि विसंज्ञो ज्वरवेगार्ताः सक्रोध एव वीक्षते सदोषशब्दञ्च शक्रुद्रवं स्रवति वेगवत् लिङ्गानि एतानि जानीयात् ज्वरमोक्षे विचक्षणः बहुदोषस्य बलवान् प्रायेणाभिनवो ज्वरः सत्क्रियादोषपक्त्या चैदमुञ्चन्ति सदा सुदारुणं कृत्वा दोषावसाद वेगं क्रमात् उपरमन्ति ये तेषामदारुणो मोक्षो ज्वराणां चिरकालिनां विगतक्रमसन्तापम् अव्यथं विमलेन्द्रियं युक्तं प्रकृतिसत्त्वेन विद्यात् पुरुषमज्वरं सज्वरो ज्वरमुक्तश्च विदाहिनी गुरुणी च असात्म्यन्नपानानि विरुद्धानि च वर्जयेत् व्यायामतिचेष्टाश्च स्नानम् अत्यशनानि च तथा ज्वरशमं याति प्रशान्तो जायतेन च व्यायामं च व्यवायं च स्नानं चङ्क्रमणानि च ज्वरमुक्तो न सेवेत् यावन् बलवान् भवेत् असञ्जातबलो यस्तु ज्वरमुक्तो निषेवते वर्जम् अन्नरसस्तस्य पुनरावर्तते ज्वरः दुर्वृतेषु च दोषेषु यस्य वा विनिर्वते स्वल्पेन अप्यपचारेण तस्य व्यावर्तते पुनः चिरकालपरिक्लिष्टं दुर्बलं हीनतेजसम् अचिरेण एव कालेन सहन्ति पुनरागताः अथवापि परिपाकं धातुष्वेव क्रमात्मनः यान्ति ज्वरं कुर्वन्तस्तते तथाप्यकुर्वते दीनतां श्वयतुं ग्लानिं पाण्डुतां नन्नकामतां कण्डूत्कोटपिडका कुर्वन्त्यग्निं च ते मृदुम् एवम् अन्येऽपि च कदा व्यावर्तन्ते पुनर्गताः अनिर्घातेन दोषाणाम् अल्पे अपि हितैर्नूनां निवृत्ते अपि ज्वरे तस्माद् यथा वस्तं यथा बलं यथा प्राणं हरेत् दोषं प्रयोगैर्वा शमं नयेत् मृदुभिः शोधने शुद्धिर्यापना वस्तयो हिता हिताश्रलघो यूषा चाङ्गलामिषजारसा अभ्यङ्गोद्वर्तनस्नान धूपनानि अञ्जनानि च हितानि पुनरावृते ज्वरे तिक्तघृतानि च गुरु अभिषन्द्य सात्म्यानां भोजनात् पुनरागते लङ्घन उष्णोपचारादिः क्रमकार्यश्च पूर्ववत् किराततिक्तं तिक्तामुस्तं पर्पटको अमृता घ्नन्ति पीतानि च अभ्यासात् पुनरावर्तकं ज्वरम् तस्याम् अवस्थायां ज्वरितानां विचक्षणः ज्वरक्रियाक्रम अपेक्षि कुर्यात् तच्चिकित्सितं रोगराट् सर्वभूतानामन्तकृद्दारुणो ज्वरः तस्माद् विशेषस्तस्य यतेत् प्रशमेऽभिषक् तत्र श्लोकः यथाक्रमं यथा प्रश्नम् उक्तं ज्वरचिकित्सितम् अत्रेयेण अग्निवेशाय भूतानां हितकाम्यया इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सितस्थाने ज्वरचिकित्सितं नाम तृतीयोऽध्यायः। अतो रक्षासूत्र कृत्यानां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां नागापिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तु निवासाश्च पान्तु त्वां ते नमस्कृताः पान्तु त्वान् मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वे च सागराः अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन्ते पर्जन्या अभिरक्षतु प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलम् चक्षु सूर्य दिशश्रोत्रे चन्द्रमा पातु ते मनः नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वाप्यायन्त्यापो रोमाणि औषधयस्तथा आकाशं खानिते पान्तु देहं तव वसुन्धरा वैश्वानरशिरः पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवौ एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वां सततं पान्तु दीर्घमायुरावाप्नुहि स्वस्ति ते भगवान् ब्रह्मा स्वस्ति देवाश्च कुर्वतां स्वस्ति अग्निश्चैव वायुश्च स्वस्ति देवास इन्द्रगाः पितामहः कृता रक्षा स्वस्ति आयुर्वर्धतां तव ईतयस्ते प्रशाम्यन्तु सदा भवगतव्यताः इति स्वाहा एतैः वेदात्मकैः मन्त्रैः कृत्या व्याधिविनाशनैः मयैव कृतरक्षस्तुं दीर्घमायुरावाप्नुहि। धन्यवाद।